ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रतः क्षत्रियो विराट्। श्मशानवासी मांसांसि खर्पराशि स्मरान्तकृत्। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः। कङ्कालः कालशमनः कलाकाष्ठातनु कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागपाशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिलोचनो ज्वलन्नेत्र स्त्रीशिखी च त्रिलोकपः। त्रिनेत्रातनयो डिम्बः शान्तः शान्ता जनप्रियः। बटुको बहुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः शूरो हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः सिद्धः शङ्करः प्रियबान्धवः। अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखीशकः। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कङ्कालधारी मुण्डी च नागयज्ञोपवीतिकः। जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा। शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतानिषेवितः। कामी कलानिधिः कान्तः कामिनी वशकृद्वशी। सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णोरितीव हि। अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः। ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रतः क्षत्रियो विराट्। श्मशानवासी मांसांसि खर्पराशि स्मरान्तकृत्। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः। कङ्कालः कालशमनः कलाकाष्ठातनु कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभागवान्। नागहारो नागपाशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिलोचनो ज्वलन्नेत्र स्त्रीशिखी च त्रिलोकपः। त्रिनेत्रातनयो डिम्बः शान्तः शान्ता जनप्रियः। बटुको बहुवेशश्च खट्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः शूरो हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः सिद्धः शङ्करः प्रियबान्धवः। अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखीशकः। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कङ्कालधारी मुण्डी च नागयज्ञोपवीतिकः। जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा। शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः। बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतानिषेवितः। कामी कलानिधिः कान्तः कामिनी वशकृद्वशी। सर्वसिद्धिप्रदो वैद्यः। प्रभुर्विष्णोरितेव हि। अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः।